ओम नमो भगवते वासुदेवाय। दशमस्कंधः अथैकोनत्रिंशोऽध्यायः। श्रीशुक उवाच। भगवानपि तारात्रिः शरदोत्फुल्लमल्लिकाः वीक्षरन्तुं मनश्चक्रे योगमायामुपाश्रितः। तदोडुराजः ककुभः करैर्मुखं प्राच्या विलिम्पन्नरुणेन सन्तमैः। सचार्षणीनामुदगाच्छुचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः। दृष्ट्वा कुमुदवन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौ कलं वा मदृशां मनोहरम्। निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसाः। आजग्मुरन्योन्यमलक्षितोद्यमाः स यात्र कान्तो जवलोलकुण्डलाः। दुहन्त्योभियुः काश्चित् दोहं हित्वा समुत्सुकाः। पयोधिश्रित्य संयाव मनुद्वास्या परायुः। परिवेशयन्त्यस्तद्धित्वा पाययन्त्यः शिशून् पयः। शुश्रूषन्त्यः पतीन् काश्चित् दशनन्त्योपास्य भोजनम्। लिम्पन्त्यः प्रमिजन्त्योऽन्या अञ्जन्त्यः काश्च लोचने। व्यत्यस्तवस्त्राभरणाः काश्चित् कृष्णान्तिकं ययुः। तावार्यमाणाः पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृतात्मानो न न्यवर्तन्तमोहिताः। अन्तर्गृहगताः काश्चित् गोप्यो लब्धविनिर्गमाः। कृष्णं तद्भावनायुक्ता दध्युर्मीलितलोचनाः। दुःसह प्रेष्ठविरह तीव्रतापधुताशुभाः। ध्यानप्राप्ताच्युताश्लेष निर्वृत्त्या क्षीणमङ्गलाः। तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः। जहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः। राजोवाच कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने। गुणप्रवाहो परमस्तासां गुणधियां कथां। श्रीशुक उवाच। उक्तं पुरस्तादेतत्ते चैद्यः सिद्धिं यथा गतः। द्विषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः। नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतो नृप। अव्ययस्याप्रमेयस्य निर्गुणस्य गुणात्मनः। कामं क्रोधं भयं स्नेह मैक्यं सौहृदमेव च। नित्यं हरौ विदधतो यान्ति तन्मयतां हिते। न चैवं विस्मयः कार्यो भवता भगवत्यजे। योगेश्वरेश्वरे कृष्णे यत एतद्विमुच्यते। तादृष्ट्वान्तिकमायाता भगवान् व्रजयोषितः।
अवदत् वदताम श्रेष्ठो वाचः पेशैर्विमोहयन्। श्री भगवानुवाच स्वागतं वो महाभागाः प्रियं किं करवाणि वः व्रजस्यानामयं कश्चित् ब्रूतागमनकारणम्। रजन्ने सा घोररूपा घोरसत्त्वनिसेविता प्रतियात व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमाः मातरः पितरः पुत्रा भ्रातरः पतयश्च वः विचिन्वन्ति ह पश्यन्तु मा क्रिढ्वं बन्धुसाध्वसम्। दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुना निललीलैजत् तरुपल्लवशोभितं तदयातमाचिरं गोष्ठं शुश्रूषध्वं पतीन् सतीः क्रन्दन्ति वत्सा बालाश्च तान् पाययत दुह्यत। अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगता ह्युपपन्नं वः प्रीयन्ते मय्यन्तवः भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण्यः प्रजानां चानुपोषणम्। दुःशीलो दुर्भगो वृद्धो जडो रोग्यधनोऽपि वा पतिः स्त्रीभिर्नहातव्यो लोकेप्सुभिरपातकी अस्वर्ग्यमयशस्यं च फल्गुकृच्छ्रं भयावहं जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रियाः। श्रवणाद्दर्शनाद्ध्यानान् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहान्। श्रीशुक उवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभासितं विषण्णा भग्नसङ्कल्पाश्चिन्तामापुर्दुरत्ययाम्। कृत्वा मुखान्यवसुचः श्वसनेन सुस्यात् बिम्बाधराणि चरणेन भुवं लिखन्त्यः। अस्रौ रूपात्तमसिभिः कुचकुङ्कुमानि तस्थुर्मृजन्त्यौरुदुःखभराः स्म तूष्णीम्। प्रेष्ठं प्रियेतरमिव प्रतिभासमाणं कृष्णं तदर्थविनिवर्तित सर्वकामाः। नेत्रे विमृज्य रुदितो पहते स्म किञ्चित् संरम्भगद्गदगिरो ब्रुवतानुरक्ताः। गोप्य ऊचुः मैवं विभोर्हति भवान् गदितुं नृशंसं सन्त्याज्य सर्वविषयास्तव पादमूलं भक्ता भजस्व दुरवग्रहमात्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षून्। यत्पात्यपात्यसुहृदामनुवृत्तिरङ्ग स्त्रीणां स्वधर्म इति धर्मविदा त्वयोक्तम् अस्त्वेव मे तदुपदेशपदे त्वयीशे प्रेष्ठो भवास्तनुभृतां किल बन्धुरात्मा। कुर्वन्ति हि त्वयि रतिं कुशलाः स्व आत्मन् नित्या प्रिये पतिसुतादिभिरार्तिदैहिकीं तन्नः प्रसीद परमेश्वरमास्म छिन्द्या आसाम्भृतां त्वयि चिरादरविन्दनेत्र।
चित्तं सुखेन भवता परितं गृहेषु यन्निर्विशत्युतकरावपि गृह्यकृते पादौ पदं न चलतास्तव पादमूलात् यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वदधरामृतपूरकेण हासावलोककलगीतजहृच्छयाग्निम् नो चेद्वयं विरहजाग्न्युपयुक्तदेहा ध्यानेन यामपदयोः पदवीं सखेते यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्ताक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्मतत्प्रभृतिनान्यसमक्षमङ्ग स्थातुं त्वयाभिरमितावत पारयामः श्रीर्यत्पदाम्बुजरजश्चकमे तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्यजुष्टम् यस्याः स्ववीक्षणकृतेऽन्यसुरप्रयासस्तद्वद्वयं च तव पादरजः प्रपन्नाः तन्नः प्रसीद वृजिनार्दन ते घ्रिमूलम् प्राप्ता विसृज्य वसतिस्त्वदुपासनासाः त्वत्सुन्दरस्मितनिरीक्षण तीव्रकाम तप्तात्मनां पुरुषभूषण देहि दास्यम् वीक्ष्यालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधं हसितावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षसि यैकरमणं च भवामदास्यः कास्त्र्यङ्गते कलपदायतमूर्झितेन सम्मोहितार्यचरितान्न चले त्रिलोक्याम् त्रैलोक्यसौभगमिदं च निरीक्ष्यरूपं यद्गोद्दुजद्रुममृगाः पुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगोप्ता तन्नो निधेहि करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरसु च किङ्करीणाम् श्रीशुक उवाच इति विक्लवितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपी रात्मा रामोऽप्यरीरमत् ताभिः समेताभिरुदारचेष्टितः प्रिये क्षणोत्फुल्लमुखेभिरच्युतः उदारहासद्विजकुन्ददीधितिर् व्यरोचतैणाङ्क इवोडुभिर्वृतः उपगीयमान उद्गायन् वनिता सतयूथपः मालां बिभ्रद् वैजयन्तीं व्यचरन् मण्डयन् वनं नद्याः पुलिनमाविश्य गोपीभिर्हिमवालुकम् रेमे तत्तरलानन्द
कुमुदामोदवायुना बाहो प्रसार परिरंभ कराल कोरु नीविस्तनालभन नर्मन खाग्र पातैः छेल्यावलोकहसितैर्ब्रज सुन्दरीणा मुत्तं भयं रतिपतिं रमयाञ्चकार एवं भगवतः कृष्णान् लब्धमाना महात्मनः आत्मानं मे निरेस्त्रीणां मानिन्योऽभ्यधिकं भुवि तासां तत्सौभगमदं वीक्षमानं च केशवः प्रसमाय प्रसादाय तत्रैवान्तरधीयत। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कंधे पूर्वार्धे भगवतो रासक्रीडावर्णनं नामैकोनत्रिंशोऽध्यायः श्रीकृष्णार्पणमस्तु।